ष्मष्टोत्तरशतनामावलिः ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुलभ्यै नमः ॐ परमात्मिकायै जयि नमः ओम स्वाहाय जयि नमः ओम स्वधा जयि नमः ओम सुधा जयि नमः ओम धन्या जयि नमः ओम हिरण्मया नमः ओम लक्ष्मी जयि नमः ओम नित्य पुष्टाये नमः ओम विभावद्ये दाय नमः ॐ बुद्ध्यै नमः ॐ अनघाय नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ दीप्ताय नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयाय पद्महस्ताय नमः ओम पद्माक्षय नमः ओम पद्मसुंदर्यै नमः ओम पद्मोद्भवाय नमः ओम पद्ममुख्यै नमः ओम पद्मनाभप्रियाय नमः ओम रमाकांताय नमः प्रसन्नाय नमः ॐ प्रसादाभिमुखाय नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्दुशीतलाय नमः ॐ नमः ॐ आह्लादज शिवङ्कर्यै नमः ॐ सत्यै नमः ॐ विमलाय नमः ॐ विश्वजन्य नमः ॐ पुष्टय नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ शान्ताय नमः ॐ शुक्लमल्याम्बराय नमः ॐ श्र नमः ॐ भास्कर्यै शस्विन्यै नमः ॐ वसुन्धराय नमः ॐ उदाराङ्गाय नमः ॐ हरिण्यै नमः ॐ हेममालिन्यै नमः ॐ धनधान्यकर्त्यै नमः ॐ सिद्धये नमः ॐ सैणसौम्याय नमः ॐ शुभायै नमः ॐ ॐवेश्मगतानन्दाय नमः ॐ वरलक्ष्म्यै सुप्रदाय नमः ॐ शुभदायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयाय नमः ॐ जयायै नमः ॐ मङ्गलाम्बादेव्यै नमः ॐ विष्णुवक्षस्थलस्थिताय नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्षायै नमः ॐ नारायणसमाश्रितायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रवनिवारिण्यै नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ ॐकालज्ञानसम्पन्नाय नमः ॐ भुवनेश्वर्यै नमः शशतनाम पूजां समर्पयामे